ऋणग्रस्तस्य ऋणविमोचनार्थम् अंगारकस्तोत्रमन्त्रः। स्कन्द उवाच ऋणग्रस्तनराणां तु ऋणविमुक्तिः कथं भवेत्। ब्रह्मोवाच वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदं। श्री अंगारकमन्त्रस्य श्रीगौतमऋषिः अनुष्टुप् छन्दः। अंगारको देवता मम ऋणविमोचनार्थे जपे विनियोगः। ध्यानं रक्तमाल्यांबरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदच्छधरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मजा कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः हृष्टे कर्ता च हर्ता च सर्वदेवैश्च पूजितः। फलश्रुति एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्य संशयः। अंगारक महीपुत्र भगवान् भक्तवत्सल नमोस्तुते ममाशेष ऋणमासु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुडोदनैः मंगलं पूजयित्वा तु मंगलाहानि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदाग्रतः ताच्च प्रमज्जायेत्पश्चात् वामपादेन संस्पृशान्। मूलमन्त्रम् अंगारक महीपुत्र भगवान् भक्तवत्सल नमोऽस्ते ममाशेष ऋणमासु विमोचय एवं कृते न संदेहो ऋणं हित्वा धनी भवेत् महतीं श्रियमाप्नोति ह्यपरो धनदो युवा। अर्घ्यं भूमिपुत्र महातेजा स्वेदोद्भव पिनाकिनः ऋणर्थस्त्वां प्रपन्नोऽस्मि गृह्णार्घ्यं नमोऽस्तुते।